ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं वयं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु अपत्याधिकारप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे तत्र 29 अथवा 39 पाठः सम्पन्नः। तस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः। तत्र पुत्रान्तादन्यतरस्याम् इति नाम पुत्रान्तात् शब्दात् फिञ् प्रत्ययः विकल्पेन भवति, तस्य कुगागमः अपि विकल्पेन भवति। उदीचां मते, प्राचां मते तु अदन्तत्वात् इञ एव भवति। अतः गार्गीपुत्रकायिणिः, गार्गीपुत्रायिणिः, गार्गीपुत्रिः इति रूपत्रयं तत्र सिद्ध्यति। ततश्च अग्रिमं सूत्रम् अस्माभिः पठितं प्राचामवृद्धात् भिन्बहुलम् इति। तत्र उदाहरणं पठितं ग्लुचुकायनिः, तत्र भिन् प्रत्ययः भवति इति। ततः परं सूत्रं पठितं मनोर्जातावञ्यतौ शुक्चा इति। जात्यर्थे गम्यमाने मनुशब्दात् ऐ प्रत्ययः भवति, शुक् प्रत्ययोपि क्षन्तव्यः यत् प्रत्ययोपि भवति। मनु इति प्रकृतेः च शुगागमः भवति। अयः पक्षे मानुषः इति रूपं भवति, यतः पक्षे मनुष्यः इति रूपं भवति। यतः पक्षे अर्थात् यत् प्रत्ययस्य पक्षे इत्यर्थः। ततः परम् अस्माभिः सूत्रं पठितं जनपदशब्दात् क्षत्रियादञ् इति। तत्र जनपदक्षत्रिययोर्वाचकात् ऐ स्यात्, नाम ऐ इति प्रत्ययः भवति अपत्यार्थे गम्यमाने इति। तत्र इक्ष्वाकोः अपत्यं राजापा इत्यस्मिन् अर्थे अस्माभिः ऐक्ष्वाकः ऐक्ष्वाकौ इति रूपद्वयं साधितं। तत्र बहुवचनस्य तु रूपम् अस्माभिः साधनीयं वर्तते। एतत् सूत्रगतः विचारः च अस्माभिः क्रियमाणः वर्तते। तत्र च यद्रूपं साधितम् ऐक्ष्वाकः इति, तत्र दाण्डिनायन हास्त्यनायन इत्यादि सूत्रे ऐक्ष्वाक इति शब्दपाठसामर्थ्यात् निपातनात् तत्र टिलोपः अस्माभिः मन्यते अथवा क्रियते। ततः परं जनपदशब्दात् क्षत्रियादञ् इति सूत्रादारभ्य ते तद्राजाः इति सूत्रात् प्राक् एतैः 5 सूत्रैः ये प्रत्ययाः विहिताः तेषां प्रत्ययानां कश्चन अर्थविशेषः भवति। अतः सः अर्थविशेषः अत्र एकेन वार्तिकेन पूर्वमेव अस्माकं कृते स्फुटीकृत्य प्रदत्तः। तत्र क्षत्रियसमानशब्दात् जनपदात् तस्य राजन्यपत्यवत् इति अस्माभिः एकं वार्तिकम् अपि आरब्धं वर्तते। तत्र क्षत्रियवाचकशब्देन समानशब्दः जनपदवाचकः यः तस्मात् जनपदवाचकात् शब्दात् षष्ठ्यन्तात् राजन्यर्थे अर्थात् राजनि अर्थे गम्यमाने अपत्यवदेव प्रत्ययाः भवन्ति इति तत्र वार्तिकस्य अस्माभिः अर्थः ज्ञातः। तत्र च उक्तं मूले तद्राजमाचक्षाणः तद्राजः इति अन्वर्थसंज्ञा सामर्थ्यात्, नाम एतस्याः वार्तिकस्य मूलं किं भवति, कुतः इदं वार्तिकं निर्गतम् इति चेत् तत्र अग्रे ते तद्राजाः इति वक्ष्यते। नाम जनपदशब्दात् क्षत्रियादि इत्यतः आरभ्य ते तद्राजाः इत्यतः पूर्वं विद्यमानैः सूत्रैः ये प्रत्ययाः विधीयन्ते ते प्रत्ययाः
तद्राजसंज्ञकाः भवन्ति। तद्राजसंज्ञा च या वर्तते सा संज्ञा अनवर्थनामा वर्तते। तद्राजमाचक्षाणः तद्राजः नाम तत्र तद्राजसंज्ञायाः व्युत्पत्तिः इत्थं तत्र क्रियते। नाम तस्य राजा तद्राजः तत्र समासान्तः प्रत्ययः भवति। अतः तद्राजः इति तत्र नाम विशिष्टा या काचित् संज्ञा एतेषां प्रत्ययानां विहिता तेन ज्ञायते यत् प्रकृते तस्य राजा इत्यस्मिन् अर्थे अपत्यवदेव प्रत्ययाः अग्रे भविष्यन्ति इति कश्चन विशेषः एतेन वार्तिकेन अस्माकं कृते बोध्यमानः अस्ति। अपि च जनपदशब्दात् क्षत्रियादि इति सूत्रम् एतच्च वार्तिकम् एतद्द्वयस्य सूत्रस्य एकम् उदाहरणं दृष्टं वर्तते। अपि च सूत्रस्य सम्बन्धः एतेन वार्तिकेन अपि वर्तते। अग्रे च तद्राजसंज्ञापन्नाः अथवा तद्राजसंज्ञा भवति येषां प्रत्ययानां तेषां प्रत्ययानां विधानं यैः सूत्रैः अग्रे करिष्यते ते प्रत्ययाः तैः सूत्रैः अपि अस्य वार्तिकस्य सम्बन्धः अस्माभिः ज्ञातव्यः। वार्तिकेन अर्थविशेषस्य स्फोरणं तत्र कृतं वर्तते तावदेव। विधानं तु सूत्रैः करिष्यते। समीचीनं। तच्च उत्तरोत्तरम् उदाहरणेषु अपि अस्माकं स्पष्टता भविष्यति। उत्तरोत्तरम् उदाहरणानां सिद्धीकरणसमये अपि अस्य वार्तिकस्य प्रयोजनं तत्र अनेन वार्तिकेन विशिष्टः यः अर्थः उक्तः तस्य अर्थस्य च स्फोरणम् अग्रिमेषु उदाहरणेषु अपि भविष्यति। एतेन अस्माकं ते तद्राजाः इति पठिष्यमाणसंज्ञायाः तद्राजसंज्ञायाः अपि काचित् किञ्चन तत्र स्पष्टीकरणम् इदानीमारभ्येपि किञ्चित् जायमानं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। तथा च अयादिप्रत्ययानां तद्राजसंज्ञकानां राजवाचकत्वमपि विज्ञायते इति राजन्यपि वाच्ये ते भवन्ति इति विज्ञायते इत्यर्थः। पश्यन्तु, स्पष्टतया लिखितवान् व्याख्याता अपि। नाम राजनिवाच्ये अपि नाम राजा अपि तत्र अवगम्यते एतैः प्रत्ययैः। नाम राजनि अर्थे अपि एते प्रत्ययाः भवन्ति। अपत्यवद् एव अत्र प्रत्ययाः भवन्ति। अपि इति यत् प्रयुक्तं तेन अपत्यार्थेऽपि भवन्ति इति सद्यः विवरणेन ज्ञायमानं वर्तते। उदाहरणानां रूपसिद्धिवेलायाम् इतोपि विषयः स्फुटतान् यास्यति इति एतावान् विषयः तत्र अस्माभिः पाठे पठितः। एवञ्च एते तत्र अयं तत्र 29 पाठः सम्पन्नः। तदधुना प्रकरणस्यास्य अपत्याधिकारप्रकरणस्यास्य 40 पाठः भवति तत्र आरब्धः। अस्मिन् पाठे वयं तदेव व्याख्यातारम् अनुसरन्तः अग्रे गच्छामः। कथयति पञ्चालानामिति। मूले पश्यन्तु किमुक्तवान्। पञ्चालानां राजा पाञ्चालः। कथयति बहुवचनान्तमिदं देशविशेषनाम इति खलु। किं पञ्चाल इति बहुवचनान्ते प्रयुज्यते। देशविशेषस्य नाम विशेषः अयं भवति इति। कुतः कथयति भाष्ये तथैव प्रयोगदर्शनात्। नाम भाष्ये तथैव प्रयोगः दृश्यते अतः कृत्वा। कथयति द्वयं मगध एकं सूत्रं पठिष्यते अचिरेण। द्वयं मगध कलिङ्गसूरमसादण इत्यत्र भाष्ये नेषो नाम जनपदः इति कश्चन जनपदः वर्तते। तस्य नेषः इति नाम
वर्तते। नेषो नाम जनपदः इति दर्शनात् देशवाचिनः अपि एकवचनमिति ज्ञेयं। समीचीनम्। नाम देशवाचिनां शब्दानां तत्र एकवचनत्वमपि भवति, बहुवचनत्वमपि भवति इति। बहुवचनत्वं कुतः ज्ञायते? तत्र भाष्यस्य एव उदाहरणं दृष्ट्वा निर्णयामः। किं? पञ्चालानां राजा पाञ्चालः इति। समीचीनम्। अपि च तत्र एकवचनत्वमपि भाष्यप्रयोगसामर्थ्येन तत्र साध्यते। नेषो नाम जनपदः इति। सम्यक्। अतः तत्र बहुधा जनाः जिज्ञासां कुर्वन्ति, यदि देशविशेषस्य बहुवचनत्वेन वयं नाम स्वीकुर्मः। एवं खलु? यथा अद्यतनलोके अपि विद्वांसः तथा प्रयुञ्जते। कथं? केरलेषु अद्यत्वे वृष्टिः एव नास्ति एवं कथयन्ति। तर्हि केरले इति देशविशेषस्य नाम वर्तते। केरले अद्यत्वे वृष्टिरेव नास्ति इत्यपि तत्र एकवचनमपि श्रूयते। तर्हि तत्र विदुषां वचस्सु तथा रीत्या बहुवचनं कदाचित् एकवचनं वा श्रुत्वा वयं भ्रान्ताः भवामः। किं भोः, अत्र एकवचनं किमर्थम् अथवा बहुवचनत्वं किमर्थं? तदर्थं तादृशजिज्ञासायाम् अवश्यम् अस्माभिः जनपदशब्दात् क्षत्रियादयः इति वा अथवा एतदस्ति खलु सत्यं। जनपदशब्दात् क्षत्रियादयः इत्यत्र भाष्ये उक्तम् उदाहरणं किं? पञ्चालानां राजा पाञ्चालः। तत्र पञ्चालानाम् इति बहुवचनत्वं प्रयुक्तं। समीचीनम्। अतः एवं रीत्या बहुवचनं तत्र भाष्यप्रयोगसामर्थ्यात् अथवा ऋषिप्रयोगसामर्थ्यात् अस्माभिः अङ्गीकर्तव्यं। विशिष्टा काचित् व्युत्पत्तिः अत्र यदि स्यात् सा तु अग्रे ज्ञास्यते। तत्रैव एकवचनमपि द्वयं मगध इति सूत्रे भाष्ये नेषो नाम जनपदः इति प्रयोगवशात् तत्र नेषः इति एकवचनं प्रयुक्तम् इति कृत्वा एकवचनमपि भवति। तदेव व्याख्याता कथयन्नस्ति। इति दर्शनात् देशवाचिनः अपि एकवचनम् इति ज्ञेयम् इति। एवं खलु? जनपदो देशः इति पूर्वमेव उक्तवान् अस्ति व्याख्याता। भवतु नाम अग्रे कथयति। जनपदशब्दादिति किम्? अस्तु, आदौ उदाहरणं द्रष्टव्यं। तर्हि पञ्चालानां राजा पाञ्चालः। सम्यक्। पञ्चाल आम् अपि च तत्र प्रत्ययः कः? ऐ इति। केन? जनपदशब्दात् क्षत्रियादञ् इति। सम्यक्। अतः प्रकृते पञ्चाल इति शब्दात् ऐ प्रत्यये सति तत्र आदिवृद्धौ अकारलोपे सति, नाम लकारोत्तरवर्तिनः अकारस्य लोपे सति पाञ्चाल इति रूपं भवति। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पाञ्चालः इति सिद्ध्यति इत्यर्थः। समीचीनम्। कथयति, अग्रे कथयति। प्रत्युदाहरणं प्रस्तौति। कः? व्याख्याता। जनपदशब्दादिति किम्? नाम जनपदशब्दात् क्षत्रियादयः, नाम जनपदवाचकः यः शब्दः सः क्षत्रियवाचकोऽपि यदि, तर्हि तादृशात् तत्र ऐ इति प्रत्ययः भवति इति खलु सूत्रे उक्तं। तत् जनपदशब्दादिति कुतः उक्तम् इत्युच्यते। किं तर्हि? कथयति। द्रुह्योः अपत्यं द्रौह्यवः कश्चन वर्तते, तस्य नाम वर्तते द्रुह्यु इति। उकारान्तः एषः शब्दः। एवं खलु? अतः कथयति अणेव, नाम अत्र अणेव भवति इति। यतः द्रुह्यु इति शब्दः जनपदवाचकः नास्ति इति कृत्वा क्षत्रियवाचकस्तु स्यात्।
अतः अणेव भवति, अय् न भवति। तत्र सः शब्दः जनपदवाचकोऽपि अपेक्षितः, क्षत्रियवाचकोऽपि अपेक्षितः, तदा एव एषः अण् भवति इति। सम्यक्। आम्, तर्हि तत्र पञ्चालानां राजा इति पश्यन्तु, तत्र विग्रहः कथं कृतः अस्ति। पञ्चालानां राजा इति उक्तम्। अतः तत् वार्तिकवशात् अस्माभिः ज्ञातं, नाम राजनी अर्थे गम्यमाने अपत्यवत् प्रत्ययाः भविष्यन्ति इति यदुक्तं, तदपि इदानीं वार्तिकस्य अर्थं मनसि स्थापयन्तः अग्रे वयं पठिष्यामः। समीचीनम्। अस्तु, तर्हि प्रत्युदाहरणं वयं पश्यन्तः स्मः। द्रुह्योरपत्यं द्रोह्यवः। कथं? द्रुः क्षन्तव्यः, द्रुह्यु ततः अण्, आदिवृत्तिः द्रौह्यु ओर्गुणः, द्रौह्यो अवादेशः, द्रौह्यव द्रौह्यव, सुप्रत्ययः सस्यऋत्विसर्गे सति द्रौह्यवः इति सिद्ध्यति। कथयति? तद्राजत्वाभावात् बहुत्वेन लुकु इति। नाम अत्र अञ एव न विहितः, अण् विहितः, अण् च तद्राज प्रत्ययविधायकेषु सूत्रेषु न पठ्यते। कुतः? एवं किल तत्र तद्राजसंज्ञकानां प्रत्ययानां विधायकानि सूत्राणि अस्माभिः ज्ञातानि एव वर्तन्ते। जनपदशब्दात् क्षत्रियादीं साल्वेगान्धारिभ्यां च द्वयं मगधकलिङ्गसूर्मसादण वृद्धेतुकोसराजादान्यं कुरुणादिभ्यो ण्यः साल्वावयवप्रत्ययरथकलकौडाश्मकादीम् इति षट् सूत्राणि, इति षड्भिः सूत्रैः ये प्रत्ययाः विधीयन्ते, ते प्रत्ययाः तत्र तद्राजसंज्ञकाः वर्तन्ते। तत्र यद्यपि द्वयं मगधकलिङ्गसूर्मसादण इत्यत्र अण् श्रूयते, परन्तु सः तु परिगणितैः शब्दैः एव पठितः वर्तते, द्रुह्युशब्दात् नास्ति। अतः प्रकृते द्रौह्यव इति शब्दे यः अण् वर्तते सः तद्राजसंज्ञकः नास्ति। तद्राजसंज्ञकः सः यदि नास्ति तर्हि तद्राजस्य बहुश्रुतेनैव स्त्रियाम् इत्यनेन सूत्रेण बहुवचने विद्यमानस्य तस्य लुगपि न भवति इति। समीचीनम्। आम्, यत्तु पूर्वम् ऐक्ष्वाकः ऐक्ष्वाकौ इति साधितं, तत्र बहुवचनस्य रूपे तु लुक् अग्रे वक्ष्यते। स च लुक् तु अस्माभिः तद्राजस्य बहुश्रुतेनैव स्त्रियाम् इति द्वैतीयकेन सूत्रेण साधनीयं वर्तते। नाम द्वितीयाध्यायस्थेन सूत्रेण साधनीयं वर्तते, तत्तु अग्रे आगमिष्यति इति। जनपदशब्दात् क्षत्रियादीम् इति एतस्य सूत्रस्य एकं प्रत्युदाहरणं भवति। इदानीम् अग्रे कथयति, क्षत्रियादिति किं? नाम जनपदवाचकः सन् सः शब्दः क्षत्रियवाचकोऽपि स्यात् इति खलु उक्तं। तर्हि क्षत्रियवाचकं यदि नास्ति तर्हि अपि एते प्रत्ययाः न भवन्ति। तत् कथयति अग्रे, प्रत्युदाहरति किं? पञ्चालो नाम कश्चित् ब्राह्मणः इति। कस्यचित् ब्राह्मणस्य नाम वर्तते। पञ्चालशब्दः कस्यचन जनपदस्य नाम अर्थात् देशविशेषस्य नाम अस्ति, अङ्गीक्रियते, परन्तु कस्मिंश्चित् प्रसङ्गे सः शब्दः ब्राह्मणस्य अपि वाचकः वर्तते। तर्हि ब्राह्मणस्य वाचकत्वविवक्षायां तत्र अयम् ऐ प्रत्ययः न भवति, अपि तु तस्यापत्यं पाञ्चालिः इत्येव भवति। अतः अदन्तात् ञेव तत्र भवति। सम्यक्। अतः पञ्चालस्य अपत्यं नाम पञ्चालाख्यः यः ब्राह्मणः वर्तते तस्य अपत्यं पाञ्चालिः इति भवति। सम्यक्। अतः पाञ्चालिः, पाञ्चाली, पाञ्चालयः एवं हरिवत्-रूपाणि भविष्यन्ति। आम्, पाञ्चाली इति या स्त्री काचित् वर्तते तत्र तु भिन्नः विषयः वर्तते, सः अपि प्रयोगः अग्रे चिन्तयिष्यते। समीचीनम्। एवं वैदेहिः, विदेहस्य अपत्यं पुमान्।
एवमेव नाम विदेहः विदेः इति शब्दः देशवाचकोऽपि वर्तते, परन्तु तत्रैव ब्राह्मणवाचकः अपि अस्ति। यदि नाम क्षत्रियवाचकः यदि नास्ति तर्हि ब्राह्मणविवक्षायां तत्र ऐं प्रत्ययः न भवति, अपि तु अदन्तात् अत्र इयेव भवति इत्यर्थः। अतः विदेह इय आदिवृद्धिः, हकारोत्तरवर्तिनः अकारस्य लोपः, वैदेह इ वैदेहि सुप्रत्ययः, सस्य ऋत्वे विसर्गे सति वैदेहिः इति रूपं सिद्ध्यति इत्यर्थः। समीचीनम् इति कश्चन प्रत्युदाहरणेनापि जनपदसूत्रस्थः विशेषः अस्माभिः स्फुटीकृतः। समीचीनम्। इदानीम् अग्रे कानिचन वार्तिकानि तत्र सन्ति। वार्तिकद्वयमेव, तत् पठित्वा पुनः अग्रिमं सूत्रं वयं प्रवेक्ष्यामः। वार्तिकं भवति पूरोरण् वक्तव्यः इति कश्चन शब्दः पूरुशब्दः तत्र कथयति व्याख्याता। तत्र पदच्छेदः द्रष्टव्यः आदौ। पूरोः, पूरु इति शब्दस्य उकारान्तस्य तत्र पञ्चम्यन्तम् इदं पदम् अथवा षष्ठ्यन्तमपि वक्तुं शक्यते। अण् इति विधीयमानं प्रथमान्तं, वक्तव्यः इति प्रथमान्तं भवति पदं। सम्यक्। अग्रे कथयति पूरोरಣಿति पूरुशब्दस्य जनपदवाचित्वाभावात्। पूरुशब्दः यः वर्तते सः जनपदवाचकत्वं तस्य नास्ति। कथयति प्राग्दीव्यतीये अणिसिद्धे। यदि जनपदवाचकत्वं नास्ति तर्हि क्षत्रियवाचकत्वं कदाचित् स्यात्, परन्तु जनपदवाचकत्वं नास्ति। तर्हि किं कथयति जनपदवाचित्वाभावात् प्राग्दीव्यतीये अणिसिद्धे। तर्हि जनपदवाचकत्वम् अस्य नास्ति, तर्हि किमर्थमत्र पृथक्तया अणवक्तव्यः तद्राजप्रकरणस्य मध्ये आगत्य? प्राग्दीव्यतोण् इत्यनेन एव सूत्रेण तत्र अणः सिद्धिः भवितुमर्हति खलु, एवं किल? अतः कथयति प्राग्दीव्यतीये अणिसिद्धे तद्राजसंज्ञार्थं वचनं। नाम इदं वचनं तद्राजसंज्ञार्थं वर्तते इति। नाम अस्य तद्राजसंज्ञा अपेक्षिता। तद्राजसंज्ञा कुतः? बहुश्रुतेने तत्र तद्राजस्य बहुश्रुतेनैव स्त्रियां बहुवचने लुक् यथा स्यात् तथा। सम्यक्। अग्रे कथयति देशवाचित्वे तु द्वयम् अगध इत्येव सिद्धम् इति। देशवाचकत्वं यदि स्वीकर्तव्यं तर्हि द्वयम् अगधकलिङ्गसूर्मसाधरण इत्यनेन एव अण तत्र सिद्धं भवति इत्यर्थः। तद् अग्रे वक्ष्यते। तर्हि अस्तु, रूपं किं साधनीयं? पौरवः। सम्यक्। तर्हि तदेव पुरोः अपत्यं पुमान् इति विग्रहे तत्र पौरवः इति रूपं भवति। तर्हि अत्रापि वार्तिकस्य प्रवृत्तिः वक्तव्या। नाम तद्राजसंज्ञा अस्य भवतु। नाम राजनि अपत्यवत् प्रत्ययाः भवन्ति इति यदुक्तं तस्य वार्तिकस्य अभिप्रायः अत्रापि अस्माभिः अवगन्तव्यः। पूरुशब्दस्य देशवाचित्वं यदि, तर्हि तु अग्रे पठिष्यमाणसूत्रेण एव तत्र अण प्रत्ययः भविष्यति इत्यपि कश्चन विचारः अत्र वार्तिककारेण उच्यमानः वर्तते। परन्तु जनपदः नाम देशः इति पूर्वमेव उक्तवान् अस्ति व्याख्यातः। नाम जनपदः देशः भवति इत्यर्थः। समीचीनं। तर्हि देशवाचित्वे इति यदि कथयति
तर्हि देशवाचित्य नाम परिगणिताः एव केचन देशविशेषाः तत्र द्वयम् अगधे इत्यनेन सूत्रेण कथयिष्यन्ते। तत्र पूर्वशब्दः अपि कदाचित् अन्तर्भूतः यदि स्यात् तर्हि तत्र अण् तेनापि सिद्ध्यति। परन्तु यत्र जनपदवाचकत्वम् अस्य न भवति तत्र तु अण् एतेन वार्तिकेन वक्तव्यः इति भावः। अतः पूर्वशब्दात् अणिसति आदिवृद्धिः ओर्गुणः पौरव पौरो अवादेशः पौरव अपौरव सुप्रत्ययः सस्य ऋत्विसर्गे सति पौरवः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः इति एकं वार्तिकमत्र पठितम्। अग्रिमं वार्तिकं कथयति व्याख्याता पाण्डोर्ड्यणिति। मूले उक्तं खलु पाण्डोर्ड्यण्। कथयति वाच्यति शेषः। पाण्डुशब्दः यः वर्तते तस्मात् ड्यण् इति प्रत्ययः वक्तव्यः। सम्यक्। राजनि अपत्यवत् अस्मिन् अर्थे इति। तर्हि कथयति अग्रे। अस्तु आदौ रूपं साधयामः। पाण्डु इति शब्दात् तत्र अग्रे वक्ष्यति एषः स्वयमपि वक्ष्यति, तत्र रूपसिद्धिमपि वक्ष्यति। तत्र पाण्डोर्देशस्य पाण्डुः यः वर्तते देशवाचकोऽपि वर्तते। पाण्डोः देशस्य राजा वा इत्यर्थः। पाण्डोः अपत्यं पाण्डोः देशस्य राजा वा इति अग्रे व्युत्पत्तिं कथयित्वा रूपसिद्धिं करिष्यति। वयं तत्रैव द्रक्ष्यामः। सद्यः व्याख्याता किं कथयन्नस्ति अग्रे तत् पश्यामः। कथयति इह श्वेतगुणवाचिनः युधिष्ठिरपितृवाचिनश्च। नाम पाण्डुशब्दः श्वेतार्थे अपि व्यवह्रियते, श्वेतगुणार्थे अपि व्यवह्रियते। अतः तस्मिन् अर्थे अथवा युधिष्ठिरपितृवाचिनश्च पाण्डोर्न ग्रहणम्। अनयोः द्वयोः अपि अत्र ग्रहणं नास्ति इत्युच्यते। एवं खलु। तत्र युधिष्ठिरः महाभारते तस्य पिता प्रसिद्धः पाण्डुः धृतराष्ट्रस्य अनुजः। एवं खलु। कार्तवीर्यस्य पुत्रः शान्तनोः च पौत्रः। भवन्तः यदि महाभारतस्य ऐतिह्यं यदि पश्यन्ति तर्हि तत्र महाभारतस्थानि इमानि पात्राणि ज्ञातानि भवन्ति। कार्तवीर्यस्य न विचित्रवीर्यस्य। शान्तनोः पुत्रः विचित्रवीर्यः, विचित्रवीर्यस्य च पुत्रौ तत्र धृतराष्ट्रः ज्येष्ठः, ततः कनिष्ठः पाण्डुः, ततः अपि कनिष्ठः विदुरः। अस्तु। तर्हि तस्य पुत्रस्य पाण्डोः तु अत्र तस्य पितुः नाम युधिष्ठिरस्य पितुः पाण्डोः च 5 अपत्यानि कर्णं मेलयित्वा 6 अपत्यानि आसन् इति जानीमः वयं। तत्र युधिष्ठिरपितृवाचिनश्च पाण्डोः तु अत्र ग्रहणं न भवति। तर्हि श्वेतगुणवाचकः यः पाण्डुशब्दः तस्यापि अत्र ग्रहणं न भवति वार्तिके। युधिष्ठिरपितृवाचकः यः पाण्डुशब्दः तस्यापि ग्रहणं न भवति अत्र वार्तिके पाण्डुशब्देन। कथयति कुतः जनपदादित्युक्तेः। तत्र जनपदात् इति अनुवर्तनमत्र आगच्छति। नाम जनपदवाचकः सः शब्दः अपेक्षितः इति कारणात् इति कथयति व्याख्याता। तस्य च पाण्डुदेशाधिपतिराजत्वाभावात् इति। नाम तस्य कस्य श्वेतगुणवाचकस्य अपि च युधिष्ठिरपितृवाचकस्य इति अहं चिन्तयामि। श्वेतगुणवाचकः कश्चन पाण्डुदेशस्य अधिपतिः नासीत्। युधिष्ठिरस्य पिता यः आसीत् सः अपि पाण्डुदेशस्य अधिपतिः नासीत् खलु। एवमेव ऐतिह्यम् अस्ति।
पाण्डुदेशस्य अधिपतिराजत्वाभावात्। तस्य स्वामित्वं नासीत्, राजत्वमपि नासीत्। कौरवाः सर्वदापि वञ्चनां कृत्वा सः तं न प्रापितवन्तः राजसिंहासनं प्रति। आम्, तस्य पुत्रः युधिष्ठिरः पश्चात् सर्वेषां पराजयं कृत्वा सिंहासने नाम राजसिंहासने उपविष्टः इति अस्ति। अतः तादृशस्य अत्र ग्रहणं नास्ति इति कथयति एषः। समन्वयनम् इतोपि अत्र ऐतिह्यं दृष्ट्वा सम्यक्तया ऐतिह्यं ज्ञात्वा व्याख्यातुः पङ्क्तिषु अत्र समन्वयनं वयं कर्तुं शक्नुमः। उदग्रन्थे अपि इमाः युक्तयः सन्ति वा इति द्रष्टुं काचित् अपेक्षा अस्ति। भवतु नाम। तर्हि कथयति पाण्ड्यः इत्यस्य रूपस्य सिद्धिं करोति। किं पाण्डोः अपत्यं पाण्डोः देशस्य राजा वा इति। नाम पाण्डोः अपत्यम् इत्यस्मिन् अर्थे अपि एते सन्ति के? नाम अपत्यार्थे अपि सन्ति एते तद्राजसंज्ञकाः प्रत्ययाः, अपि च राजनि अर्थे अपि वर्तन्ते। अतः एव एतादृशं विग्रहं दर्शयति व्याख्याता। किं कथयति? पाण्डोः अपत्यम् अथवा पाण्डोः देशस्य, नाम पाण्डुः इति यः देशवाचकः वर्तते शब्दः, तस्य राजा वा कः भवति? पाण्ड्यः इति भवति। अतः पाण्डु इति शब्दात् तत्र ड्यण् इति प्रत्ययः। समीचीनं। ड्यणः य इति अवशिष्यते। समीचीनं। तत्र पाण्डु य आदिवृद्धिः पाण्डु आदिवृद्धिः पर्जन्यवल्लक्षणप्रवृत्त्या एव भवति। पाण्डु य। समीचीनं। ततः ड्यणः डित्वं कुतः? टेः इत्यस्य सूत्रस्य प्रवृत्त्यर्थं। टेः इत्यनेन डितिपरतः पाण्डु इत्यत्र विद्यमानः यः टिः उ इति तस्य लोपः भवति। पाण्ड् य पाण्ड्य सुप्रत्ययः सस्यरुक्तविसर्गे पाण्ड्यः इति रूपं भवति। एवं खलु? यः तु युधिष्ठिरपितृवाचकः तस्मात् तु अपत्यार्थे अणप्रत्ययः अतः पाण्डवः इति रूपं भवति इत्यपि तत्र बुद्धौ अस्माभिः एकत्र स्थापनीयम्। समीचीनम्। इति कश्चन विशेषः एतद्वार्तिकगतः। एवञ्च एतावता अस्माभिः जनपदशब्दात् क्षत्रियादयः इति सूत्रस्थः विचारः, अपि च क्षत्रियसमानशब्दात् जनपदात् तस्य राजन्यपत्यवत् इति वार्तिकस्थः विचारः। एतद्वार्तिकस्थः विचारः तु तद्राजप्रकरणपरिसमाप्तेः प्रवर्त्स्यति। नाम अग्रे पञ्चशेषु सूत्रेषु अयं विचारः तत्र प्रवृत्तः भविष्यति। समीचीनं। ततः च तत्र अग्रे पूर्वोरणवक्तव्यः पाण्डोर्ड्यण् इति च वार्तिकद्वयस्थः विचारः अपि सम्पन्नतां गतः। इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। परन्तु अग्रिमं सर्वमपि सूत्रं क्षत्रियसमानशब्दात् जनपदात् तस्य राजन्यपत्यवत् इति वार्तिकार्थम् इति वार्तिकेन यः अर्थः उक्तः, एतावता च अस्माभिः ज्ञातं यत् अपत्यार्थेपि एते प्रत्ययाः भवन्ति, अपि च तद्राजार्थे अपि एते प्रत्ययाः भवन्ति। नाम तस्य राजा इत्यस्मिन् अर्थे अपि एते प्रत्ययाः भवन्ति इति एतावता यत् अस्माभिः ज्ञातं वर्तते तद्बुद्धौ स्थापयन्तः वयम् अग्रिमाणि सूत्राणि पठिष्यामः। इतः अतिरिक्तः विशेषः कश्चन यः भविष्यति सः तु तत्तत् सूत्रे अस्माभिः पठिष्यते एव। समीचीनं। भवतु नाम। अग्रिमं सूत्रं भवति साल्वे अगान्धारिभ्यां च
इति। अत्र द्वे पदे सूत्रे स्तः साल्वेयगान्धारिभ्याम् इति। तत्र पञ्चमी विभक्तिः भवति, द्विवचनञ्च भवति। च इति अव्ययपदं भवति। कथं विग्रहः इति चेत् साल्वेयश्च गान्धारिश्च साल्वेयगान्धारी ताभ्यां साल्वेयगान्धारिभ्याम् इतरेतरयोगद्वन्द्वसमासो भवति। अत्र जनपदशब्दात् क्षत्रियादञ् इति अनुवर्तते। समर्थानां प्रथमाद्वा तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। समीचीनम्। इदानीम् एतावत् पठित्वा ततः सूत्रार्थं प्रति आगन्तव्यमस्ति। यद्यपि स्पष्टः एव, तथापि किं कथयति व्याख्याता इति पश्यामः। आम्, व्याख्याता अग्रिमं विचारम् आरब्धवान् अस्ति। मूले शेषपूर्णेन सूत्रार्थः उक्तः अस्ति, तं पश्यामः। आभ्याम् अपत्येयं, नाम आभ्याम्, आभ्यां काभ्यां साल्वेयगान्धारिभ्याम् इति। साल्वे इति शब्दात् गान्धारी इति शब्दात् च अपत्यार्थे ऐ इति प्रत्ययः भवति इति कथयति। ननु साल्वेयगान्धारिशब्दौ अव्युत्पन्नौ इति। अव्युत्पन्नौ अव्युत्पन्नप्रातिपदिकत्वेन स्वीक्रियेते। समीचीनम्। किं कथयति, साल्वेयगान्धारशब्दौ अव्युत्पन्नौ देशक्षत्रियोभयवाचिनौ इति। नाम देशवाचकः अपि, देशवाचकौ अपि एतौ स्तः, क्षत्रियवाचकौ अपि एतौ स्तः। सम्यक्। ताभ्यां, ताभ्यां काभ्यां साल्वेयगान्धारिभ्यां खलु जनपदशब्दात् इञ् सिद्धे, नाम जनपदवाचिनौ एतौ भवतः, अतः जनपदशब्दात् इञ् प्रत्यये सिद्धे किमर्थम् इदम् इत्यत आह। वस्तुतः जनपदशब्दात् इञ् सिद्धे इति न वक्तव्यम्, ऐ सिद्धे इति वक्तव्यं, वा न वा। एतावता जनपदशब्दात् अस्माभिः इञ् प्रत्ययः न पठितः, अञ् इति प्रत्ययः खलु पठितः। अतः अत्र किञ्चित् पाठभेदं द्रष्टुकामः अहं वर्तते। साल्वेयगान्धारिभ्याम्, आं, तत्र बालमनोरमाकारेण एतत् गोपालदत्तपाण्डेवर्येण सम्पादिते पाठे ननु साल्वेयगान्धारशब्दौ अव्युत्पन्नौ देशक्षत्रियोभयवाचिनौ ताभ्यां जनपदशब्दात् इञ् सिद्धे, अयमपि इञ् सिद्धे इति कथयति। तत्तो बोधिनिकारः किमपि कथयति वा। वृद्धेतिति तप्रकरणं किं, कौमारः कौमारिशब्दो, तेनापि अन्यः विचारः। अस्तु, तर्हि पाठद्वये इञ् सिद्धे इति दृष्टम्। कथम् इञ् शब्दः, नाम अकारान्तत्वात् इञ् वा इति। परन्तु इञ् न स्यात् इति मम भाति। कुतः? यतः प्रकृतसूत्रेण अञ् प्रत्ययः विधीयमानः वर्तते, इञ् प्रत्ययः न विधीयमानः वर्तते। अतः ताभ्यां जनपदशब्दात् इञ् सिद्धे इति वक्तव्यस्य अपेक्षया अञ् सिद्धे इति वक्तव्यम्। अतः अत्र दी इति दि इति अस्ति खलु, तस्य स्थाने द इति कर्तव्यः इति मम बुद्धिः।
अग्रे विशेषः अत्र यदि स्यात् तर्हि तु भवन्तः सुधीयः श्रोतारः मां निर्देक्ष्यन्ति एव। सम्यक्। आम्, अस्तु। किमर्थं तर्हि अहम् अयम् एव स्वीकुर्वन् अस्मि। अयि सिद्धे किमर्थमिदम् इत्यतः आह, नाम इदं सूत्रं तर्हि कुतः तर्हि तस्य कथयति मूले किं वृद्धेत् इति ञोपवादः। वृद्धेत् कौसलाजादाञ् इति उत्तरसूत्रं वर्तते। नाम अनन्तरसूत्रं किं वर्तते? द्वयं मगधकलिङ्गसूरमसादण ततः अग्रिमं सूत्रं वृद्धेत् कौसलाजादाञ् इति। नाम तेन सूत्रेण अत्र ञ यथा प्राप्तः न स्यात्। तत्र वृद्धसंज्ञकेभ्यः शब्देभ्यः ञ इति प्रत्ययः विधीयते। तेन एतत् शब्दद्वयमपि किं साल्वेय इति शब्दः अपि च तत्र गान्धारी इति च शब्दः उभयोः वृद्धसंज्ञा अस्ति। पश्यन्तु अवधानेन। कुतः? वृद्धिर्यस्याचामादिस्तद्वृद्धम्। अतः वृद्धसंज्ञां निमित्तीकृत्य तत्र वृद्धेत् कौसलाजादाञ् इत्यनेन ञङ् प्रत्ययः प्राप्तः स्यात्। यङ् तु आभ्यां नापेक्षितः। अतः एव अत्र सति जनपदवाचित्वे अपि क्षत्रियवाचित्वे अपि उभाभ्यां शब्दाभ्यां तत्र जनपदशब्दात् क्षत्रियादि इत्यनेनैव अञि सिद्धे पुनः अत्र ञङः प्रवृत्तिः न भवतु, तस्य अपवादार्थं तस्य बाधनार्थम् इदं सूत्रम् आरब्धम् इत्यर्थः। तच्च मूले उक्तमेव यत् वृद्धेत् इति ञङोपवादः। सम्यक्। अस्तु। आम्, मूले तु सूत्रार्थः कृतः। पश्यन्तु किम् आभ्याम् अपत्ये सर्वत्र एवमेव वक्ष्यते अग्रे, परन्तु वार्तिकस्य तत्र पठितस्य प्रवृत्तिः कर्तव्या। किं क्षत्रियसमानशब्दात् जनपदात् तस्य राजन्यपत्यवत् इति। अतः तद्राजार्थे अपि नाम तस्य राजा इत्यस्मिन् अर्थे अपि भविष्यति, अपि च तस्यापत्यम् इत्यस्मिन् अर्थे तु भविष्यत्येव। नाम तद्राजार्थे अपत्यवत् प्रत्ययाः अपि अत्र भविष्यन्ति इत्युक्तमेव अस्ति। अतः तादृशः अर्थः सर्वोपि अग्रे बुद्धौ स्थापनीयः। समीचीनम्। अतः तत्र साल्वेयानां राजा अथवा साल्वेयस्य अपत्यम् इति वा विग्रहः अत्र कर्तव्यः। कस्य? साल्वेयः इति रूपस्य। तर्हि साल्वेय इति शब्दात् अञ् इति प्रत्ययः पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः यकारोत्तरवर्तिनः अकारस्य लोपः साल्वेय् साल्वेय सुप्रत्ययः सस्य ऋत्वे विसर्गे सति साल्वेयः इति रूपं सिद्ध्यति। एवमेव गान्धारः। तत्र गान्धारेः एवं खलु गान्धारी इति शब्दः पठितः खलु। तर्हि गान्धारीणां राजा अथवा गान्धारेः अपत्यम् इत्यस्मिन् विग्रहे तत्र गान्धारी इति शब्दात् अञ् क्षन्तव्यः। अञ् इत्यनेन साल्वेय गान्धारिभ्यां च इत्यनेन अञ् प्रत्ययः पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः इलोपः गान्धार गान्धार सुप्रत्ययः सस्य ऋत्वे विसर्गे सति गान्धारः इति रूपं सिद्ध्यति। कथयन्नस्ति। पश्यन्तु मूले तस्य राजन्यप्येवं नाम अपत्यार्थे इमानि रूपाणि पुनः तस्य राजा
तद्राजः इति यः विशिष्टः अर्थः अस्माभिः पठ्यमानः वर्तते तस्मिन् अर्थे अपि एवमेव रूपं भवति। अतः पश्यन्तु स्पष्टः विषयः अस्माकं जायमानः वर्तते। नाम अत्र अपत्यार्थेऽपि प्रत्ययाः भविष्यन्ति, राजार्थे तद्राजार्थे अपि प्रत्ययाः भविष्यन्ति, जायमानाः च ते वर्तन्ते, विधीयमानाश्च ते वर्तन्ते अस्माभिः। समीचीनम् इति कश्चन विशेषः साल्वेगान्धारिभ्यां च इति सूत्रगतः। सम्यक्। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति द्वयं मगधकलिङ्गसूरमसादण् इति। सम्यक् पदच्छेदं पश्यामः। द्व्यङ्मगधकलिङ्गसूरमसातु इति पञ्चमी विभक्तेः एकवचनं। ततः अण् इति प्रथमान्तं नाम प्रथमाविभक्तेः एकवचनान्तं। सम्यक्। तत्र विग्रहः कर्तव्यः। कथं विग्रहः कर्तव्यः? द्व्यच्च मगधश्च कलिङ्गश्च सूरमसश्च। अत्रापि प्रथमं यत् पदम् अस्माभिः गृहीतं खलु द्व्यच्, नाम समस्तपदे अपि प्रथमं पदं यद् वर्तते द्व्यच्, तत्रापि समासः द्रष्टव्यः। द्वौ अचौ यस्मिन् सः द्व्यच्। समीचीनं। बहुव्रीहिः तत्र भवति। द्वौ अचौ यस्मिन् सः द्व्यच्। अतः सः द्व्यच् च मगधश्च कलिङ्गश्च सूरमसश्च। द्व्यङ् तत्र सन्धिवशात् चकारः ञरूपेण श्रूयते, यरोनुनासिकेनो नासिको वा। द्व्यङ्मगधकलिङ्गसूरमसं समाहारद्वन्द्वः। तस्मात् द्व्यङ्मगधकलिङ्गसूरमसात् इति पञ्चम्यन्तं तत्र भवति। इदं पदं समाहारद्वन्द्वस्थात्। ततः अण् इति प्रथमान्तम् अस्ति एव। सम्यक्। जनपदशब्दात् क्षत्रियात् इत्यस्मात् सूत्रात् जनपदशब्दात् क्षत्रियात् इति अनुवर्तते, ऐ न अनुवर्तते। कुतः? अत्र अणः आरम्भसामर्थ्यात्। समीचीनं। समर्थानां प्रथमाद्वा तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् तत्प्रत्ययः परश्च ये तत्सर्वमपि अत्र अनुवर्तते। समीचीनम् इति तत्र पदच्छेदः भवति। अनुवर्तनविचारश्च कृतः। सूत्रार्थः द्रष्टव्यः। तत्र तत्र नाम जनपदक्षत्रियाभिधायिभ्यः नाम जनपदक्षत्रियवाचकाः ये सन्ति शब्दाः के, ये द्व्यच्काः वर्तन्ते अथवा मगध शब्दः अथवा मगधप्रान्ते मगधशब्दः यः वर्तते, कलिङ्गशब्दः यः वर्तते, सूरमस इति च यः शब्दः वर्तते। सम्यक्। नाम द्व्यच्काः शब्दाः ये जनपदवाचकाः अपि वर्तन्ते, क्षत्रियवाचकाः अपि वर्तन्ते। ते मगधशब्दः यः जनपदक्षत्रियवाचकः, कलिङ्गशब्दः यः जनपदक्षत्रियवाचकः, सूरमस इति शब्दः च यः जनपदक्षत्रियवाचकः। सम्यक्। तादृशात् प्रातिपदिकात् अपत्यार्थे तद्राजार्थे च अण् इति प्रत्ययः भवति। सम्यक् इति अर्थः। इदानीं व्याख्यानम् अनुसरामः। मूले च पश्यामः किं किम् उक्तम्। अञोपवाद इति तत्र मूले पश्यन्तु। अञोपवादः नाम अञ् अत्र प्राप्तः केन? जनपदशब्दात् क्षत्रियादञ्। सम्यक्।
परन्तु अयन अपेक्षितः अण अपेक्षितः। कुतः कः भेदः? अयापि तानि एव रूपाणि सिद्ध्यन्ति। आदिवृद्ध्यादिकम् अयापि यथा भवति, अणा यथा भवति तद्वद् अयापि सिद्ध्यति तत्सर्वम्। इति चेत् स्वरे विशेषः। अत्र ञित्स्वरः नाम निष्पन्नेषु रूपेषु ञित्स्वरः नापेक्षितः, णित्स्वरः अपेक्षितः। अतः तत्र अयम् अणारम्भः अथवा अण इति प्रत्ययस्य आरम्भः क्रियते इत्यर्थः। समीचीनम्। अग्रे कथयति व्याख्याता। अतः किम् उच्यते? अयं प्रबाध्य अयम् अण प्रवर्तते। अतः उक्तं तत्र मूले अयोपवादः इति। समीचीनम्। अग्रे कथयति जनपदशब्दात् इति विहितस्य अयः अपवादः इत्यर्थः। स्पष्टः विषयः। द्व्यचिति मूले उक्तं द्व्यच् इति नाम उदाह्रियते इति शेषः। नाम तत्र उदाह्रियते इति क्रियापदम् अध्याहृत्य वाक्यसङ्गतिः कर्तव्या इत्यर्थः। द्व्यच् उदाह्रियते इति। तत्र नाम तादृशाः शब्दाः इदानीम् अग्रिमेषु उदाहरणेषु स्वीकृताः यद्व्यच्काः वर्तन्ते, येषु द्वौ एव अचौ स्तः, किञ्च तौ ते च शब्दाः जनपदक्षत्रियवाचकाः अपि वर्तन्ते इति कथयति व्याख्याता। अङ्गवङ्ग सुह्य सुह्य न सुह्म इति सुह्म अङ्गवङ्गसुह्म इत्येते द्व्यचः देशक्षत्रियवाचिनः। तत्र मूले उक्तवान् किम्? आङ्गः वाङ्गः सौह्यः इति। कथयति अङ्गस्यापत्यम् इति विग्रहः। सम्यक्। तर्हि नाम इत्यादिविग्रहः, तत्र आदिशब्दः योजनीयः। अन्यत्रापि अयं विग्रहः कर्तव्यः। अङ्गस्यापत्यं, वङ्गस्यापत्यं, सुह्मस्यापत्यम्, एते द्व्यच्काः वर्तन्ते। तर्हि अङ्गस्यापत्यम् इत्यस्मिन् अर्थे अणप्रत्ययः आङ्गः, वङ्गस्यापत्यं वाङ्गः, सुह्मस्यापत्यं सौह्मः। सर्वत्र आदिवृद्धिः वर्तते। तत् प्रातिपदिकस्य च अकारस्य लोपः वर्तते। सुप्रत्यये सति सस्यरुत्तविसर्गे सति च आङ्गः वाङ्गः सौह्मः इत्यादीनि रूपाणि सिद्धानि भवन्ति। सम्यक्। अङ्गस्यापत्यम् इत्यपि अथवा अङ्गदेशस्य राजा अथवा अङ्गानां राजा इत्यपि तत्र अस्माभिः विगृहीतुं शक्यते। कुतः? तद्राजसंज्ञात्वात्। एतेषां तद्राजसंज्ञा अस्ति। तस्य च अर्थस्फोरणं वार्तिकेन कृतमेव। क्षत्रियसमानशब्दात् जनपदात् तस्य राजन्यपत्यवत् इति। अस्तु। अग्रिमः शब्दः कः वर्तते? सूत्रे मगध। अतः मगधस्य तत्र अपत्यं राजा वा किल, अथवा मगधानाम् अपत्यं राजा वा इत्यस्मिन् अर्थे अण मागधः इति सिद्ध्यति। आदिवृद्धिः अलोपादिकं जानन्ति भवन्तः। एवं कलिङ्गानां राजा अपत्यं वा कालिङ्गः इति। अत्रापि अणप्रत्ययः आदिवृद्ध्यादिकं सर्वं स्पष्टमेव। एवमेव तत्र सूरमसानां राजा वा अपत्यं वा इति इत्यत्र तदेव अणप्रत्ययः। अतः सौरमसः इति रूपं सिद्ध्यति इत्यर्थः। अग्रे कथयति तस्य राजन्यप्येवं नाम अङ्गस्य नाम अत्र उदाहृतेषु सर्वत्र न केवलम् अङ्गस्य अपत्यमित्येव, परन्तु अङ्गस्य राजा इत्यर्थे अपि इत्यर्थः। तदेव कथयति अग्रे व्याख्याता। अङ्गादिदेशस्य राजा इति विग्रहः, अयमपि विग्रहः तत्र कर्तव्यः। अतः अपत्यार्थः अपि अस्ति, अत्र राजार्थोऽपि वर्तते, अर्थात् तद्राजार्थोऽपि अत्र वर्तते। समीचीनम्। इति कश्चन विशेषः
एतत् सूत्रगतः भवति द्व्यं मगधकलिङ्गसूरमसादन् इति। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रम् इत्थं भवति। वृद्धेत् कोसलाजादां यं तस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। वृद्धेत् कोसलाजादात् पञ्चमी विभक्तेः एकवचनं भवति। यं इति प्रथमाविभक्तेः एकवचनं भवति। अत्र प्रथमे पदे अपि अत्रापि प्रथमे पदे समाहारद्वन्द्वः वर्तते। कथं विग्रहः इति चेत् वृद्धश्च इत्च कोसलश्च अजादश्च वृद्धेत् कोसलाजादं समाहारद्वन्द्वः सम्यक्। तस्मात् वृद्धेत् कोसलाजात् द्वितीयं पदं ञ इति प्रत्ययः। तत्र आदौ ञ इति अनुबन्धः वर्तते। य इति असहितः य इति तत्र प्रत्ययः भवति। अपरश्च अनुबन्धः तत्र ङ इति वर्तते। ङित्करणस्य भिन्नं प्रयोजनं भवति स्वरेषु, ङित्करणस्य च भिन्नं प्रयोजनं भवति। सम्यक्। आम्, तर्हि सूत्रार्थः द्रष्टव्यः। मूले सूत्रार्थः न उक्तः, साक्षात् उदाहरणानि समारब्धानि। व्याख्यात्रा सूत्रार्थः उच्यमानः वर्तते। कथयति जनपदक्षत्रियोभयवाचकात्, नाम तदेव सर्वम् अनुवर्तते, अनुवृत्तिः अपि चिन्तनीया। जनपदशब्दात् क्षत्रियात् तदत्र अनुवर्तते। अतः अपि च समर्थानां प्रथमाद्वा तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वम् अनुवर्तते। समीचीनम्। अतः तत्र सूत्रार्थः क्रियते जनपदक्षत्रियोभयवाचकात्, नाम जनपदवाचकोऽपि वर्तते क्षत्रियवाचकोऽपि यः वर्तते तस्मात्। वृद्धसंज्ञकात् प्रथमः विषयः कः उक्तः सूत्रे? वृद्धसंज्ञकात्। पुनः द्वितीयः विषयः कः उक्तः? इत् इति वर्णविशेषः। शब्दस्वरूपम् अध्याहार्यम्। अतः तत्र अथवा प्रातिपदिकात् इति आगच्छति खलु, अतः तदन्तविधिः भवति। तेन किं लभ्यते? इदन्तात् इति। अतः वृद्धसंज्ञकात् इदन्तात् कोसलात् अजादाच्च, एते सर्वेपि ये सूत्रे परिगणिताः। किं कथयति? अपत्ये ञ इत्यर्थः, नाम ञ इति प्रत्ययो भवति इत्यर्थः। समीचीनम्। अग्रे कथयति वृद्धादिति। मूले उक्तवान् खलु, वृद्धात् उदाह्रियते इत्यर्थः, अथवा उदाह्रियते इति तत्र शेषः, नाम तस्य अध्याहारः कर्तव्यः। समीचीनम्। वृद्धसंज्ञकात् तत्र उदाहरणद्वयं प्रस्तुतं। किम्? आम्बष्ठ्यः, सौवीर्यः। सम्यक्। तर्हि कथं तत्र विग्रहः इति चेत् आम्बष्ठानां राजा अपत्यं वा। अतः अम्बष्ठ तत्र आम्बष्ठ इति शब्दात्, कस्मात् शब्दात्? आम्बष्ठ इति शब्दात् तत्र प्रत्ययः भवति ञ इति प्रत्ययः। तस्य य इति अवशिष्यते। आदिवृद्धिः पर्जन्यवल्लक्षणप्रवृत्त्या। कुतः? आम्बष्ठ इति शब्दः वृद्धसंज्ञकः अस्ति इति पश्यन्तु। अतः अत्र अयं प्रत्ययः भवति। अतः आम्बष्ठ य, ञः किम् अवशिष्यते? कः अवशिष्यते? य। अतः पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः ठकारोत्तरवर्तिनः अकारस्य लोपः। आम्बष्ठ य आम्बष्ठ्य, सुप्रत्ययः सस्य ऋत्वविसर्गे सति आम्बष्ठ्यः इति रूपं सिद्ध्यति इत्यर्थः। सम्यक्।
अग्रिममुदाहरणं सौवीरः इति उदाहरणं खलु दत्तम्। अतः तत्र कथं विग्रहः? सौवीराणां राजा अपत्यं वा इति विग्रहे एतेन सूत्रेण ञङ् सौवीर य आदिवृद्धिः अलोपः पर्जन्यवल्लक्षणप्रवृत्त्या एव अत्रापि आदिवृद्धिः भविष्यति। रेफोत्तरवर्तिनः अकारस्य लोपः सौवीर असौवीर सुप्रत्ययः सत्स्वेरुत्तविसर्गे सति सौवीरः इति उदाहरणं सम्भवति। व्याख्याता कथयति आम्बष्ठसौवीरशब्दौ जनपदक्षत्रियो भयवाचकौ इति। सम्यक्। अवशिष्टानि उदाहरणानि सूत्रस्यास्य तत्र अग्रिमे पाठे अस्माभिः द्रक्ष्यन्ते। अद्यतनपाठे तावत् एतावन्तमेव विषयं पठित्वा वयम् अग्रे नाम पाठस्य उपसंहरणं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अपत्याधिकारप्रकरणस्यास्य तत्र 40 पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।